ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಕಾತ್ಯಾಯನಿ ದುರ್ಗಾ ತಾಯಿಯ ಆರನೇ ರೂಪ ದೇವಿ ಸರ್ವ ಜೀವಿಗಳನ್ನು ಲಾಲನೆ ಪಾಲನೆ ಮಾಡ್ತಾರೆ ಈ ಶಕ್ತಿಶಾಲಿ ಕಾತ್ಯಾಯನಿ ಮಂತ್ರವನ್ನು ಕೇಳೋದ್ರಿಂದ ಎಲ್ಲ ಅಡೆತಡೆಗಳು ದೂರ ಆಗ್ತವೆ ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗ್ತದೆ ವೈವಾಹಿಕ ಜೀವನ ಸುಖಮಯವಾಗಿ ಇರುವ ಹಾಗೆ ಈ ಮಂತ್ರ ನೋಡಿಕೊಳ್ತದೆ ಧೈರ್ಯ ಹೆಚ್ಚಿಸ್ತದೆ ಕ್ರೋಧವನ್ನು ಕಮ್ಮಿ ಮಾಡ್ತದೆ ಮತ್ತು ಭಕ್ತಿಯ ಶಕ್ತಿಯನ್ನು ತೋರಿಸುತ್ತದೆ ಇಷ್ಟೇ ಅಲ್ಲದೆ ಈ ಮಂತ್ರ ಮನಸ್ಸಿಗೆ ನೆಮ್ಮದಿಯನ್ನು ಸಹ ಕೊಡುತ್ತದೆ ತಾಯಿಯ ಬಗ್ಗೆ ಬೇರೆ ಬೇರೆ ಗ್ರಂಥಗಳಲ್ಲಿ ಬೇರೆ ಬೇರೆ ವಿಷಯಗಳನ್ನು ಹೇಳಿದ್ದಾರೆ ಅದರ ಬಗ್ಗೆ ಮೊದಲು ತಿಳ್ಕೊಳ್ಳುವ ಆಮೇಲೆ ಮಂತ್ರವನ್ನು ಕೇಳುವ ವಾಮನ ಪುರಾಣ ಮತ್ತು ಸ್ಕಂದ ಪುರಾಣದ ಪ್ರಕಾರ ತಾಯಿ ಎಲ್ಲ ದೇವರ ತೇಜಸ್ಸಿನಿಂದ ಹುಟ್ಟಿದ್ರು ಕಲಿಕ ಪುರಾಣದ ಪ್ರಕಾರ ಋಷಿ ಕಾತ್ಯಾಯನ ಅವರು ತಾಯಿಯನ್ನು ಪೂಜಿಸಿದ್ದರಿಂದ ಅವರಿಗೆ ಕಾತ್ಯಾಯನಿಯನ್ನುವ ಹೆಸರು ಬಂತು ವಾಮನ ಪುರಾಣದ ಪ್ರಕಾರ ದೇವಿಯ ಕಪ್ಪು ಬಣ್ಣವೇ ಕಾತ್ಯಾಯನಿ ತಾಯಿಯ ರೂಪ ತಗೊಂಡು ಶುಂಭನನ್ನು ವಧಿಸಿದ್ದು ಸ್ಕಂದ ಪುರಾಣದ ಪ್ರಕಾರ ಕಾತ್ಯಾಯನಿ ತಾಯಿ ಬಿಲ್ವ ಫಲದಲ್ಲಿ ವಾಸಿಸ್ತಾರೆ ಶಿವಪುರಾಣ ಮತ್ತು ಸ್ಕಂದ ಪುರಾಣದ ಪ್ರಕಾರ ದೇವಿ ನವದುರ್ಗೆಯರಲ್ಲಿ ಒಬ್ಬರು ಮತ್ತು ಅವರು ವೀರಭದ್ರದೇವರ ಜೊತೆ ದಕ್ಷಯಜ್ಞವನ್ನು ನಾಶಗೊಳಿಸಿದರು ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ತ್ಯಂಬಕೇಶ್ವರ ಜ್ಯೋತಿರ್ಲಿಂಗ ಎಲ್ಲಿದೆ ಅಂತ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಮಹಾರಾಷ್ಟ್ರ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಎಸ್ ಪಿ ಎನ್ ಎಸ್ ಪಿ ಎನ್ನವರೇ ಅವರೇ ಮಾಡುವುದನ್ನು ಮುಂದುವರಿಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ ಕಾತ್ಯಾಯನಿ ತಾಯಿಯ ಇನ್ನೊಂದು ಹೆಸರೇನು ಎ ಮಾಹೇಶ್ವರಿ ಬಿ ಮಹಿಷಾಸುರ ಮರ್ದಿನಿ ಸಿ ಸಿದ್ದಿದಾತ್ರಿ ಡಿ ಚಾಮುಂಡಿ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವೀಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಕಾತ್ಯಾಯನಿ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಕಾತ್ಯಾಯನಿ ತಾಯಿ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸೊಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ತೇವದಂ ಸೌಮ್ಯಂ ಲೋಚನತ್ರಯಭೂಷಿತ पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी ये तत्ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं दोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं दोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं दोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी ये तत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते एतत्ते वदनं सौम्यं दोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं लो सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु <attitudes Interestingly> नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते <yap*> वदनं सौम्यं लोचनत्रयभूषितम् <mistaken> पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं दोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते एतत्ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते एतत्ते वदनं सौम्यं दोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते एतत्ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं दोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते एतत्ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं दोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं दोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते ये तत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं दोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं दोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तुते ये तत्ते वदनं सौम्यं दोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोस्तु ते धन्यवादु